मात की जय। अब माँ मातंगी के चढ़ावा सेवा के अंतर्गत लाल तागा जिन्होंने माँ मातंगी को अर्पण किया है, मैं उनके नाम गोत्र का उच्चारण करूंगा और उनके नाम से लाल तागा माँ मातंगी को अर्पण हो रहा है। तो सर्वप्रथम विष्णु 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 पूर्वोच्चारी देवम ग्रह गुण गण विशेषण विशेषतायामस्याम सुविधो गोत्रोत्पन्नोऽहम नामोऽहम समस्त यजमानानाम कल्याणार्थम माँ मातंगी लाल धागा अर्पण कर्माहम करिष्ये। ओम कश्यप गोत्रस्य सुनील विश्वास यजमानस्य लाल धागा समर्पयामि। पुनः कश्यप गोत्रस्य विजय कुमार मांडवे लाल धागा समर्पयामि। तथा च कौशिक गोत्रस्य संदीप भट्ट यजमान द्वारा लाल धागा अर्पयामि। ओम कौशिक गोत्रस्य चैतन्य कार्तिक रचापुड़ी वेंकट लाल धागा समर्पयामि। तथा च कश्यप गोत्र उत्तरा भाद्रपद नक्षत्र श्रीमान संजीव कट्टरमल द्वारा लाल धागा समर्पयामि। पल्लवली गोत्रस्य कीर्ति सुधा गोलापल्ली नाम यजमान द्वारा लाल धागा समर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भूषाल द्वारा लाल धागा समर्पयामि। तथा च कौचस्य गोत्रस्य अरूप महापात्र लाल धागा समर्पयामि। तथा च पौचाकुला गोत्रस्य भवानी नाम यजमान द्वारा लाल धागा समर्पयामि। तथा च अच्युतानंद विश्वनाथ दास द्वारा अच्युतानंद गोत्रस्य विश्वनाथ दास द्वारा लाल धागा समर्पयामि। तथा च प्रज्ञा मोदी खैरा यजमानस्य लाल धागा समर्पयामि। तथा च कश्यप गोत्रस्य किशोर कुणाल यजमान द्वारा लाल धागा समर्पयामि। भारद्वाज गोत्रस्य अभिषेक धार द्वारा लाल धागा समर्पयामि। पट्टा मदैया RM यजमान द्वारा लाल धागा समर्पयामि। चंद्रकुल गोत्रस्य इंदुमती यजमान द्वारा लाल धागा समर्पयामि। संख्यास गोत्रस्य प्रतीक हरीश कुमार देसाई द्वारा लाल धागा समर्पयामि। तगरम गोत्रस्य पवन कल्याण गज्जला द्वारा लाल धागा समर्पयामि। व्यास गोत्रस्य जे श्रांत यजमान द्वारा लाल धागा समर्पयामि। तथा च शिव गोत्रस्य राज परिवर्धनी नाम यजमान द्वारा लाल धागा समर्पयामि। निखिल गोत्रस्य भगवान पांडे यजमान द्वारा लाल धागा समर्पयामि। हस्ते जलम आदाय अनेन कृतेन लाल धागा अर्पण कृतेन माँ मातंगी प्रीयतां नमः। इस प्रकार से जिन्होंने भी लाल धागा चढ़ावा सेवा में अपना नाम अंकित करवाया था, उनके द्वारा माँ मातंगी के श्री चरणों में लाल धागा अर्पण कर दिया गया है। अब जो है जिन भक्तों ने जो है माँ मातंगी को नारियल भेंट करने हैं, मैं उनके नाम और गोत्र के उच्चारण के द्वारा माँ मातंगी के चरणों में नारियल अर्पण करवा रहा हूँ, तो कृपया नाम गोत्र का श्रवण करें। ओम कश्यप गोत्रस्य विजय कुमार मांडवे एक नारियलम मातंगी अर्पणमस्तु। तथा च कश्यप गोत्रस्य अन्नपूर्णा बरबोरा द्वारा यजमान द्वारा नारियलम समर्पयामि। तथा च कौशिक गोत्रस्य संदीप भट्ट द्वारा नारियलम अर्पयामि। तथा च कौशिक गोत्रस्य चैतन्य कार्तिक रचा पुड़ी वेंकट यजमान द्वारा नारियलम अर्पयामि। तथा च सांडिल्य गोत्रस्य प्रणव राजेश केलकर द्वारा नारियलम अर्पयामि। तथा च कश्यप गोत्र उत्तरा भाद्रपद नक्षत्र श्रीमान संजीव कुमार कट्टरमल द्वारा नारियलम समर्पयामि। तथा च पल्लवली गोत्रस्य कीर्ति सुधा गोला पल्ली नाम यजमान द्वारा नारियलम समर्पयामि। तथा च वनवैत गोत्रस्य सिमरनजीत कौर द्वारा नारियलम अर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भूषाल द्वारा नारियलम अर्पयामि। तथा च पौचाकुला गोत्रस्य भवानी नाम यजमान द्वारा नारियलम समर्पयामि। तथा च भारद्वाज गोत्रस्य अरुणिमा मुखर्जी नाम यजमान द्वारा नारियलम समर्पयामि। तथा च कश्यप गोत्रस्य सुनील यजमान द्वारा नारियलम समर्पयामि। तथा च भारद्वाज गोत्रस्य अभिषेक धार यजमान द्वारा नारियलम समर्पयामि। तथा च गर्ग गोत्रस्य अरुण गर्ग द्वारा मां मातंगी नारियलम अर्पयामि। तथा च कश्यप गोत्रस्य अनूप अरविंद राव टोंग से यजमान द्वारा नारियलम समर्पयामि। तथा च तगरम गोत्रस्य पवन कल्याण गज्जला यजमान द्वारा नारियलम समर्पयामि। तथा च तृतीयक्षरी गोत्रस्य अजमानकर मन्नाकर मेघा माला यजमान द्वारा नारियलम समर्पयामि। तथा च तगराम यजमान द्वारा तजमान गोत्रस्य पवन कल्याण गज्जला यजमान द्वारा नारियलम समर्पयामि। तथा च तृतीय अक्षरी गोत्रस्य अजमान कर मन्ना कर मेघा माला यजमान द्वारा नारियलम समर्पयामि। तथा च घावरी गोत्रस्य सागर नाम यजमान द्वारा नारियलम समर्पयामि। तथा च कश्यप गोत्रस्य युग्म हर्ष पटेल यजमान द्वारा नारियलम समर्पयामि। तथा च व्यास गोत्रस्य द्वारा नारियलं समर्पयामि। हस्ते जलम् आदाय अनेन कृतेन यजमान द्वारा नारियल अर्पणेन श्री मामातंगी प्रियता नमः। जिन यजमानों के द्वारा श्रृंगार थाली मां मातंगी को अर्पण करनी है उनके नाम गोत्र का उच्चारण कर रहा हूं मैं, कृपया सुने। कौशिक गोत्रस्य संदीप भट्ट द्वारा श्रृंगार थालीम समर्पयामि। कौशिक गोत्रस्य संदीप भट्ट द्वारा श्रृंगार थालीम समर्पयामि। तथा च कौशिक गोत्रस्य चैतन्य कार्तिक रचापुड़ी वेंकट यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च कश्यप गोत्रस्य उत्तरा भाद्रपद नक्षत्र श्रीमान संजीव कट्टरमल द्वारा श्रृंगार थालीम समर्पयामि। तथा च पल्लवी गोत्रस्य कीर्ति सुधा गोलापल्ली यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भूषाल द्वारा श्रृंगार थालीम समर्पयामि। तथा च पौचाकुला गोत्रस्य भवानी नाम्नी यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च अत्रे गोत्रस्य श्रीलक्ष्मी यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च कश्यप गोत्रस्य रवि परमार यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च कुशल गोत्रस्य वामिका कपूर यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च कश्यप गोत्रस्य ईशानी नंदी यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च कश्यप गोत्रस्य सुनील यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च भारद्वाज गोत्रस्य अभिषेक धार यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च कश्यप गोत्रस्य मानसी भाग यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च घावरी गोत्रस्य सागर यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च टांग खत्री गोत्रस्य राजेश पुन यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च कश्यप गोत्रस्य हर्ष युग्म हर्ष पटेल यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च मिनी गोत्रस्य कामार्थी अखिल यजमान द्वारा श्रृंगार थालीम समर्पयामि। तथा च भारद्वाज गोत्रस्य मंजुला वरद यजमान द्वारा श्रृंगार थालीम समर्पयामि। हस्ते जलम आदाय चम्मच में जल ले लीजिएगा। अनेन कृतेन श्रृंगार थाली अर्पणेन श्री मां मातंगी प्रियता नमः। बोलिए मातंगी मात की जय। यजमानों ने मां मातंगी को चुन्नी अर्पण करनी है, मैं उनके नाम गोत्र का उच्चारण कर रहा हूँ, कृपया ध्यान दें। कौशिक गोत्रस्य संदीप भट्ट द्वारा चुन्नीम समर्पयामि। तथा च कौशिक गोत्रस्य चैतन्य कार्तिक रजापुड़ी वेंकट यजमान द्वारा चुन्नीम समर्पयामि। कश्यप गोत्रस्य उत्तर भाद्रपद नक्षत्र श्रीमान संजीव कट्टरमल द्वारा चुन्नीम समर्पयामि। तथा च पल्लवली गोत्रस्य कीर्ति सुधा गोलापल्ली यजमान द्वारा चुन्नीम समर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भूषाल यजमान द्वारा चुन्नीम समर्पयामि। कश्यप गोत्रस्य सुनील विश्वास यजमान द्वारा चुन्नीम समर्पयामि। तथा च कश्यप गोत्रस्य अजित कुमार बी यजमान द्वारा चुन्नीम समर्पयामि। तथा च अभिषेक धार यजमान भारद्वाज गोत्रस्य अभिषेक धार यजमान द्वारा चुन्नीम समर्पयामि। मामी डोरा गोत्रस्य एस नागेंद्र रेड्डी यजमान द्वारा चुन्नीम समर्पयामि। तथा च घावरी गोत्रस्य सागर यजमान द्वारा चुन्नीम समर्पयामि। तथा च कश्यप गोत्रस्य युग्म हर्ष पटेल यजमान द्वारा चुन्नीम समर्पयामि। हस्ते जलम आदाय अनेन कृतेन चुन्नी अर्पणेन मां मातंगी प्रियतान् नमः। ओ भाई। देख इसको रोक रहे हैं आप। अब जिन जिन यजमानों ने लड्डू अर्पण करने हैं माँ भगवती को, मैं उनके नाम गोत्र का उच्चारण करके माँ मातंगी को अर्पण कर रहे हैं। सर्वप्रथम जो है कौशिक गोत्रस्य संदीप भट्ट नाम यजमान द्वारा लड्डू समर्पयामि। तथा च कौशिक गोत्रस्य चैतन्य कार्तिक रचापुड़ी वेंकट द्वारा लड्डू समर्पयामि। तथा च सांडिल्य गोत्रस्य प्रणव राजेश केलकर यजमान द्वारा लड्डू समर्पयामि। तथा च कश्यप गोत्रस्य उत्तरा भाद्रपद नक्षत्र श्रीमान संजीव कट्टरमल द्वारा लड्डू समर्पयामि। ओम नाम पुरोंदियो। ओम पल्लवल्ली गोत्रस्य कीर्ति सुधा गोलापल्ली यजमान द्वारा लड्डू समर्पयामि। हो गया जी। उसके बाद जो है वन वैद गोत्रस्य सिमरजीत कौर द्वारा लड्डू समर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भुसाल लड्डू समर्पयामि। तथा च कश्यप गोत्रस्य सिद्धांत राजा राम राउत द्वारा लड्डू समर्पयामि। तथा च कंचेरला गोत्रस्य साईनाथ रेड्डी द्वारा लड्डू समर्पयामि। तथा च कश्यप गोत्रस्य ईशानी नंदी द्वारा लड्डू समर्पयामि। तथा च कश्यप गोत्रस्य सुनील यजमान द्वारा लड्डू समर्पयामि। तथा च सांडिल्य गोत्रस्य प्रणव जाना यजमान द्वारा लड्डू समर्पयामि। तथा च भारद्वाज गोत्रस्य अभिषेक धार यजमान द्वारा लड्डू समर्पयामि। तथा च गर्ग गोत्रस्य अरुण गर्ग यजमान द्वारा लड्डू समर्पयामि। तथा च मामी डोला गोत्रस्य एस नागेंद्र रेड्डी यजमान द्वारा लड्डू समर्पयामि। तथा च घावरी गोत्रस्य सागर नाम यजमान द्वारा लड्डू समर्पयामि। तथा च श्री वत्स गोत्रस्य समर जयदेव यजमान द्वारा लड्डू समर्पयामि। तथा च कश्यप गोत्रस्य ईशान सिंह यजमान द्वारा लड्डू समर्पयामि। हस्ते जलम आदाय अनेन कृतेन मां मातंगी लड्डू अर्पण कृतेन मां मातंगी प्रीयता नमः। लड्डू को डब्बे में जिन यजमानों ने माँ मातंगी के चरणों में कुमकुम अर्पण करना है, मैं उनके नाम ले रहा हूँ। तो सर्वप्रथम कश्यप गोत्रस्य विजय कुमार मांडवे कुमकुमम समर्पयामि। तथा च कुमकुम कश्यप गोत्रस्य अन्नपूर्णा बरबोरा यजमान द्वारा कुमकुमम समर्पयामि। तथा च कौंडिन्य गोत्रस्य लीला बहादुर खत्री यजमान द्वारा कुमकुमम समर्पयामि। तथा च कौशिक गोत्रस्य संदीप भट्ट यजमान द्वारा कुमकुमम समर्पयामि। तथा च कश्यप गोत्रस्य किशोर कुणाल यजमान द्वारा कुमकुमं समर्पयामि। तथा च कश्यप गोत्रस्य दीपाली कादम माने यजमान द्वारा कुमकुमं समर्पयामि। तथा च चैतन्य कार्तिक रजापुड़ी वेंकट यजमान द्वारा कुमकुमं समर्पयामि। तथा च सांडिल्य गोत्रस्य प्रणव राजेश केलकर यजमान द्वारा कुमकुमं समर्पयामि। तथा च कश्यप गोत्रस्य उत्तरा भाद्रपद नक्षत्र श्रीमान संजीव कट्टरमल द्वारा कुमकुमं समर्पयामि। तथा च कश्यप गोत्रस्य क्रीना हेमराजानी यजमान द्वारा कुमकुमं समर्पयामि। तथा च बचस्या गोत्रस्य शिवांगी अरमान यजमान द्वारा कुमकुमं समर्पयामि। तथा च पल्लवली गोत्रस्य कीर्ति सुधा गोलापल्ली यजमान द्वारा कुमकुमं समर्पयामि। तथा च कश्यप गोत्रस्य ज्योति ए.आई. मेहता द्वारा कुमकुमं समर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भुसाल यजमान द्वारा कुमकुमं समर्पयामि। तथा च पौचाकुला गोत्रस्य भवानी नाम्नि यजमानस्य नाम्नस्य कुङ्कुमं समर्पयामि। तथा च कश्यप गोत्रस्य अजीत कुमार बी यजमान द्वारा कुङ्कुमं समर्पयामि। कश्यप गोत्रस्य सुप्रिया भोईर यजमान द्वारा कुङ्कुमं समर्पयामि। अच्युतानंद गोत्रस्य विश्वनाथ दास द्वारा कुङ्कुमं समर्पयामि। विष्णु गोत्रस्य शुभांगिनी शेट्टी यजमान द्वारा कुङ्कुमं समर्पयामि। तथा च कश्यप गोत्रस्य पीयूष कुमार सिंह द्वारा कुङ्कुमं समर्पयामि। तथा च बागरेथा रेचा मुथा गोत्रस्य हरश्चल अमरेश जैन यजमान द्वारा कुङ्कुमं समर्पयामि। तथा च भारद्वाज गोत्रस्य प्रेमानंद के अलूर द्वारा कुङ्कुमं समर्पयामि। भारद्वाज गोत्रस्य अभिषेक धार यजमान द्वारा कुङ्कुमं समर्पयामि। अश्वनी नक्षत्र जितेश थंकप्पन आचारी यजमान द्वारा कुङ्कुमं समर्पयामि। तुलसी गोत्रस्य कर्ती वीर कुमार कुङ्कुमं समर्पयामि। सप्रा गोत्रस्य लवली कुमार सप्रा यजमान द्वारा कुङ्कुमं समर्पयामि। मामी डोला यजमानस्य मामी डोला गोत्रस्य एस नागेंद्र रेड्डी यजमान द्वारा कुङ्कुमं समर्पयामि। कश्यप गोत्रस्य अनूप अरविंद राव टोंग से यजमान द्वारा कुङ्कुमं समर्पयामि। संख्यास गोत्रस्य प्रतीक हरीश कुमार देसाई यजमान द्वारा कुङ्कुमं समर्पयामि। नीतू द्वारा कुङ्कुमं समर्पयामि। कश्यप गोत्रस्य रणजीत मैथेव यजमान द्वारा कुङ्कुमं समर्पयामि। तगरम गोत्रस्य पवन कल्याण गज्जला यजमान द्वारा कुंकुमं समर्पयामि। कश्यप गोत्रस्य अर्जुन लाइकर यजमान द्वारा कुंकुमं समर्पयामि। मन महर्षि गोत्रस्य श्याम शिरडी प्रसंत मूर्ति यजमान द्वारा कुंकुमं समर्पयामि। कश्यप गोत्रस्य हरश्चल नाम यजमान द्वारा कुंकुमं समर्पयामि। घावरी गोत्रस्य सागर यजमान द्वारा कुंकुमं समर्पयामि। तथा च श्रीवत्स गोत्रस्य समर जे जयदेव यजमान द्वारा कुंकुमं समर्पयामि। वत्स गोत्रस्य अलकाराय यजमान द्वारा कुंकुमं समर्पयामि। तथा च कश्यप गोत्रस्य युग्म हर्ष पटेल यजमान द्वारा कुंकुमं समर्पयामि। मिनी गोत्रस्य कमार्थी अखिल यजमान द्वारा कुंकुमं समर्पयामि। व्यास गोत्रस्य जे श्रांत यजमान द्वारा कुंकुमं समर्पयामि। चंद्रयान गोत्रस्य शरत आलोक पांडे यजमान द्वारा कुंकुमं समर्पयामि। शिव गोत्रस्य राज परिवर्धनी यजमान द्वारा कुंकुमं समर्पयामि। शिव गोत्रस्य गयात्री नीता अपसर गोत्रस्य यजमानस्य द्वारा कुंकुमं समर्पयामि। शिवा गोत्रस्य हम समाला जय लक्ष्मी यजमान द्वारा कुंकुमं समर्पयामि। श्रवण नक्षत्र निरूपमा दुरईराज यजमान द्वारा कुंकुमं समर्पयामि। कौशिक गोत्रस्य सत्यमंगल कमलाकर रेगे द्वारा कुंकुमं समर्पयामि। पामू नोला गोत्रस्य यजमानस्य श्रुति नाम यजमान द्वारा कुंकुमं समर्पयामि। तथा च निखिल गोत्रस्य भगवान पांडे द्वारा कुंकुमं समर्पयामि। हस्ते जलमादाय अनेन कुंकुम अर्पण कृतेन मा मातंगी प्रीयतां नमः। जिन यजमानों ने जो है फूल मालाएं माँ मातंगी को अर्पण करनी है, मैं उनके नाम गोत्र उच्चारण कर रहा हूँ और ये मालाएं वहाँ अर्पण करनी है। चलिएगा। सर्वप्रथम कौशिक गोत्रस्य संदीप भट्ट यजमान द्वारा पुष्पमालां समर्पयामि। तथा च कौशिक गोत्रस्य चैतन्य कार्तिक रचापुड़ी वेंकट यजमान द्वारा फूलमालां समर्पयामि। तथा च शांडिल्य गोत्रस्य प्रणव राजेश केलकर यजमान द्वारा फूलमालां समर्पयामि। तथा च कश्यप गोत्र उत्तर भाद्रपद नक्षत्र श्रीमान संजीव कट्टरमल द्वारा पुष्पमालां समर्पयामि। तथा च पल्लवली गोत्रस्य कीर्ति सुधा गोलापल्ली यजमान द्वारा फूलमालां समर्पयामि। तथा च बनवैत गोत्रस्य सिमिरन जीत कौर द्वारा फूलमालां समर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भूषाल द्वारा फूलमालां समर्पयामि। तथा च कौचस्य गोत्रस्य अरूप महापात्र यजमान द्वारा फूलमालां समर्पयामि। तथा च पौचा गुला गोत्रस्य भवानी नाम यजमान द्वारा फूलमालां समर्पयामि। तथा च कश्यप गोत्रस्य राहुल कुमार सिंह यजमान द्वारा फूलमालां समर्पयामि। तथा च कश्यप गोत्रस्य ईशानी नंदी यजमान द्वारा फूलमालां समर्पयामि। तथा च कश्यप गोत्रस्य सुनील यजमान द्वारा फूलमालां समर्पयामि। तथा च भारद्वाज गोत्रस्य अभिषेक धार यजमान द्वारा फूलमालां समर्पयामि। तथा च मामी डोला गोत्रस्य एस नागेंद्र रेड्डी यजमान द्वारा फूलमालां समर्पयामि। तथा च तगरम पवन कल्याण गज्जला यजमान द्वारा फूलमालां समर्पयामि। तथा च पशु पुनुल्ला गोत्रस्य धृति मिसा यजमान द्वारा फूलमालां समर्पयामि। तथा च कश्यप गोत्रस्य ईशान सिंह यजमान द्वारा फूलमालां समर्पयामि। हस्ते जलम् आदाय अनेन कृतेन पुष्पमाला अर्पणेन मा मातंगी प्रीयतां नमः। चलिए, अब जिन यजमानों ने माँ मातंगी को फूल की टोकरियां अर्पण करनी है, मैं उनके नाम ले रहा हूँ। सर्वप्रथम कौशिक गोत्रस्य संदीप भट्ट द्वारा पुष्प टोकरीं समर्पयामि। तथा च कौशिक गोत्रस्य चैतन्य कार्तिक रचापुड़ी वेंकट द्वारा पुष्प टोकरीं समर्पयामि। तथा च कश्यप गोत्रस्य उत्तर भाद्रपदा नक्षत्र श्रीमान संजीव कट्टरमल पुष्प टोकरीं समर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भूषाल यजमान द्वारा पुष्प टोकरीं समर्पयामि। पौचाकुला गोत्रस्य भवानी नाम यजमान द्वारा पुष्प टोकरीं समर्पयामि। तथा च कंचेरला गोत्रस्य साईनाथ रेड्डी यजमान द्वारा पुष्प टोकरीं समर्पयामि। भारद्वाज गोत्रस्य अभिषेक धार यजमान द्वारा पुष्प टोकरीं समर्पयामि। तथा च गर्ग गोत्रस्य अरुण गर्ग यजमान द्वारा पुष्प टोकरीं समर्पयामि। घावरी गोत्रस्य सागर नाम यजमान द्वारा पुष्प टोकरीं समर्पयामि। अच्युतानंद गोत्रस्य राजनारायण दास यजमान द्वारा पुष्प टोकरीं समर्पयामि। हस्ते जलमादाय अनेन। अनेन कृतेन पुष्पटोकरी अर्पणेन श्री मां मातंगी प्रियता नमः। जिन यजमानों ने मां मातंगी को चूड़ियां अर्पण करनी है उनके नाम ले रहा हूं मैं। ओम कश्यप गोत्रस्य अन्नपूर्णा बरबोरायम यजमानस्य चूड़ीं समर्पयामि। ओम कौशिक गोत्रस्य संदीप भट्ट यजमान द्वारा चूड़ीं समर्पयामि। ओम सांडिल्य गोत्रस्य अरनजी बेज, सांडिल्य गोत्रस्य अरनवी बेज यजमान द्वारा चूड़ीं समर्पयामि। कौशिक गोत्रस्य विपिन कुमार दास यजमान द्वारा चूड़ीं समर्पयामि। कश्यप गोत्रस्य दीपाली कादम माने यजमान द्वारा चूड़ीं समर्पयामि। चैतन्य कौशिक गोत्रस्य चैतन्य कार्तिक रचापुड़ी वेंकट द्वारा चूड़ीं समर्पयामि। सिरसाला गोत्रस्य लहरी यजमान द्वारा चूड़ीं समर्पयामि। कश्यप गोत्रस्य भाद्रपद नक्षत्र श्रीमान संजीव कट्टर मल यजमान द्वारा चूड़ीं समर्पयामि। पल्लवलीं गोत्रस्य कीर्ति सुधा गोलापल्ली यजमान द्वारा चूड़ीं समर्पयामि। तथा च धनंजय गोत्रस्य धर्मराज अधिराज भूसाल यजमान द्वारा चूड़ीं समर्पयामि। कश्यप गोत्रस्य सुश्री ऋचा यल्लप्पा गुरुव गोत्रस्य द्वारा चूड़ीं समर्पयामि। भारद्वाज गोत्रस्य अभिषेक धार यजमान द्वारा चूड़ीं समर्पयामि। पट्टा मदेया RM यजमान द्वारा चूड़ीं समर्पयामि। मामी डोला गोत्रस्य S Nagendra Reddy द्वारा चूड़ीं समर्पयामि। कश्यप गोत्रस्य अनूप अरविंद राव टोंग से यजमान द्वारा चूड़ीं समर्पयामि। संख्यास गोत्रस्य प्रतीक हरीश कुमार देसाई द्वारा चूड़ीं समर्पयामि। तगरम गोत्रस्य पवन कल्याण गज्जला यजमान द्वारा चूड़ीं समर्पयामि। वत्स गोत्रस्य अलका राय यजमान द्वारा चूड़ीं समर्पयामि। तथा च कश्यप गोत्रस्य युग्म हर्ष पटेल यजमान द्वारा चूड़ीं समर्पयामि। अनेन कृतेन चूड़ी अर्पणेन मां मातंगी प्रियतां नमः।